ஸ்ரீமன் நாராயணியம் தசகம் 82. பிரத்யும்னோ ரௌக்மினேயः सकलु तव कला शम्बरेणाहृतास्तं हत्वा रत्या सहाप्तो निजपुरमहरद् रुक्मिकन्यां च धन्यां तत्पुत्रोतानिरुद्धो गुणनिधिरवहद् रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधि मुसलिना रुक्म्यपि द्यूतवैरात्। बाणस्य सा बलिसुतस्य सहस्रबाहोर्माहेश्वरस्य महिता दुहिता किलोषा त्वत्पौत्रमेन मनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहातुराभूत्। योगिन्यतीव कुशला खलु चित्रलेखा तस्या सखी विलिखति तरुणानशेषान् तत्रानिरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात्। कन्यापुरे दयितया सुगमारमन्तं चैनं कथञ्चन बबन्धुषि शर्वबन्तौ श्रीनारदोक्त तदुदन्त दुरन्तरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुद्धाः। पुरीपालशैलप्रिय दुहितृणा तोस्य भगवान् समं भूतव्रातैर्यदुबलमशङ्गं निरुरुधे महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहप्रद्युम्नेन त्वमपि पुरहन्त्रा जगटिषे। निरुद्धाशेषास्त्रे मुमुहुषि तवास्त्रेण गिरिशे धृता भूता भीता प्रमथकुलवीरा प्रमथिता परास्कन्धस्कन्धः कुसुमशर पाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बलेनाशु बिबिते। चापानां पञ्चशत्या प्रसभमुपगते छिन्न चापेतबाणे व्यर्थे याते समेतो प्रजपतिरशनैः अज्वरी त्वज्वरेण। ज्ञानी स्तुत्वा तदत्वा तव चरितजुषां विज्वरं सज्वरोघात् प्रायोऽन्तर्ज्ञानवन्तः अपि च बहुतमसा रौद्रचेष्टा हि रौद्रा। बाणं नानायुधोक्रं पुनरपि पतितं दर्पदोषाद्वितन्वन् निर्लोनाशेषदोषं सपदि बुबुदुषा शङ्करेणोभगीतः। तद्वाचा शिष्टबाहुः द्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा दत्तमानो निजपुरमगमः सानिरुद्धः सहोषः। मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाने निलसकं विधिं वत्सस्ते ये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते। द्विजरुषाकृकलासवपुर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। श्रीहरये नमः। श्री पोन्नु गुरुवायूरप्पने शरणं। श्री चोट्टानिकरे भगवती अम्मये शरणं। आनंद चिन्मयने शरणं। नारायण अखिल गुरो भगवन् नमस्ते। सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा।